नीतिशास्त्रे कश्चन श्लोकः वर्तते। कर्तव्यमेव कर्तव्यं प्राणैः कण्ठगतैरपि अकर्तव्यं न कर्तव्यं प्राणैः कण्ठगतैरपि इति। अस्य श्लोकस्य अर्थः एवं भवति। प्राणापायस्थितावपि कर्तव्यं यद्भवति तदेव कर्तव्यम्। अकर्तव्यम् अर्थात् अविहितं यद्भवति तत् न कर्तव्यं। प्राणापायस्थितावपि तत् न कर्तव्यं तत् परित्याज्यमेवेति अस्य श्लोकस्य अर्थः। सर्वोऽपि मनुष्यः अहं कर्तव्यमेव करोमि अकर्तव्यं परित्यजामि इति भ्रान्त्या वा ज्ञानेन वा वदति। तथापि अस्य श्लोकस्य अन्वयः कस्य भवति? विवेकिनः वा अविवेकिनः वा? विवेकी तावत् यत् सत्यसिद्धतया विहितं भवति तदेव करोति, सत्यसिद्धतया यत् अविहितं भवति तत् परित्यजति। सत्यसिद्धता नाम का इत्यत्र विचारः करणीयः। आदौ सम्प्रदायः परिज्ञातव्यः। सम्प्रदायविदः किं किं कर्म विहितत्वेन परिगणयन्ति, किम् अविहितत्वेन परिगणयन्ति इति विचारः करणीयः। अत्र वेदशास्त्रपुराणसम्बद्धतया या युक्तिः जायते मनसि सा युक्तिः उत्तमा भवति। वेदशास्त्रादीनाम् अध्ययनमात्रेण युक्तेः बलं न भवति, लोकानुभवः अपि स्यात्। लोकानुभवसहितः वेदशास्त्रपुराणसम्बद्धः यः युक्तिविशेषः तेन युक्तिविशेषेण विहित अविहितयोः ज्ञानं सम्यक् सम्पाद्यते। नो चेत् अविवेकी यथा अविहितम् आचरितुम् इच्छति, विहितं परित्यक्तुम् इच्छति, एवमेव सर्वे जनाः अविहितं गृह्णीयुः, विहितं त्यजेयुः। अत एव वेदशास्त्रादीनाम् अध्ययनं कर्तव्यं, गुरुजनानाम् अनुसरणं कर्तव्यम्, अनन्तरं लोकानुभवः सम्पादनीयः। तेन कर्तव्यं यत् सम्यक् ज्ञात्वा तत् गृह्णीयात्, अकर्तव्यं परित्यजेत् इति श्लोकस्यास्य अर्थः।